विश्वा पोश्च बहुलान पूर्वे भवातो गायतनयाय संयोः विश्वानिनो दुर्गः जातवेदस्यन्दुन्ननावादुरितादिपर्षि अग्ने अत्र वन्मनसा गृणानो स्पाकं भूत्यक्षितां समर्पमदः धूपमाग्रापयामि वनस्पत्योर्भवे दिव्येर्नानागन्धे सुतंमितः आग्रे सर्वदेवानां धूपोऽयं पृथुक्षितां धूपमाग्रापयामि साक्षाद्दीपं दर्शयामि धूपदीपानुशुद्धाचमनीयं समर्पयामि अतः नैवेद्यं कृत्वा ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः शनः परशुदुर्गानि विश्वानावे वसन्तुं धुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं भैरोचनीं कर्मफले च जुष्टां दुर्गां देवेगं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं वारयानव्यो अस्मान् स्वस्ति दुर्गानि विश्वा पूश्च पृथ्वी बहुलान पर्वे भवातो गायतनयाय संयोः विश्वानिनो दुर्गः जातवेदस्यन्दुन्ननावादुरुदादिपर्षि अग्ने अत्र वन्मनसा गृणानो स्पाकं भोत्य विदातनूनां पृतनाजितकं सहमानमुग्रमग्निगं भुवेम परमासदस्तात्तु शनः परशुदुर्गानि विश्वाक्षामद्युधृतात्यग्निः प्रत्योषकमेढ्योद्वरसराश्च होतानं व्यश्चतस्ति स्वाञ्चाग्ने तनवं विप्रयस्त्वा सुभ्यं च सोपगमाय जस्वा गोभिर्जिष्ठमगिजो चिक्तं तवेन्द्र विष्णुर्सञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवीं लोके हिमादयन्तां कात्यायनाय विद्महे कन्याकुमार धीमहि तन्नो दुर्गः ప్రచోదయాత్. శ్రీమాత్రే నమః. కొద్దిగా నీళ్ళు జల నైవేద్యం పెట్టేసేయండి. కొద్దిగా నీళ్ళు జలండి. ఓం భూర్భువస్వః తస్య పితర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. సత్యం దత్తేన పరిశించామృతమృతోపస్తన్నమసి సకల దేవతాయే నమో నమః. యథాశక్తిః ప్రాణాయ స్వాహ అపానాయ స్వాహ వ్యానాయ స్వాహ ఉదానాయ స్వాహ సమానాయ స్వాహ మధ్యే మధ్యే పానీయం సమర్పయామి. హస్తో ప్రక్షాళయామి పాదో ప్రక్షాళయామి ముఖే శుద్ధ ఆచమనీయం సమర్పయామి తాంబూలార్దక్షితాం సమర్పయామి మంగళ నీరాజనం. కాలుతుందండి సరే ఎలా పట్టుకున్నా వేడిగా ఉంది. ఓం హిరణ్యపాత్రం మదో పూర్ణం దదాతి మధవ్యోసానీతి ఏకదాం బ్రహ్మణముపహారతి ఏకదేవ యజమాన ఆయుష్యేజో దదాతి సామ్రాజ్యం భోజ్యం స్వరాజ్యం వైరాజ్యం వారమేష్టకం రాజ్యం మహారాజ్యమాధిపత్యమయం సమంతపర్యాయ ఆయిష్యా సార్వభౌమ సార్వాయుషః.